अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रौपदश्च महारथ दृष्टकेतुश्च केतानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थतान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वदमेतेषा बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्ष कुरुवृत्तः पितामहः सिंहनादं विनघोच्य शङ्खो दध्मो प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रणवान् खगोमुखः सहस्रेवाभ्यहन्यन्तः सह शब्दस्तु मूलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दध्मो महाशङ्ख भीमकर्मावृकोदरः अनन्तं विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषं मणिपुष्पको काशयश्च परमेश्वास शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्वापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खा दध्मु पृथक् पृथक् सगोतो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यभिस्तान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते तनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाहं महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्य अस्मिन् रणसमुद्यमे योत्स्यमानानवीक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युक्ते प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्रापश्यन्ति स्थानः पार्थपितॄन् स पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीस्तथा
श्वशुरान् सुहृदैश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषितन्निदमब्रवीत्। अर्जुन उवाच द्रष्टव्येवं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्त्रंसते हस्तात् त्वत्कैश्चव परिदह्यते न च शक्नोम्यवस्थातु भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हन्त्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवने तव येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणं सत्यक्त्वा धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहः मातुला श्वशुरा पौत्रा शयालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि तन्तोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महे कृते निहत्य धार्तराष्ट्रान्नः का प्रतिशयजार्दनः पापमेवाश्रयेदस्मान् हत्वैतानातयायिनः तस्मान्नाहर्या वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोपोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्याभिः पापदस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्विर्जनार्दनः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृत्स्नं धर्मो विभवत्युतः अधर्माभिभवत्कृष्ण प्रत्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो योषा लुप्तपिण्डोदक्रियः दोषिरेते कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वता उत्सुन्नः कुलधर्माणां मनुष्याणां जनार्दन नरकेतु नियतं वासो भवतीत्यनुशुश्रुमः अहो बत महत्पापं कृतः व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यता यदि मां प्रतीकारं शस्त्रं शस्त्रपाणयः धार्तराष्ट्राणैर्हन्त्युं स्तमेक्षेमत्तरं भवेत्। सञ्जय उवाच एवमुक्त्वार्जुनं सङ्ख्ये रथोपस्थ उपाविशत्
विसृज्य शशरं चापं शोकसद्विघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ द्वितीयोऽध्यायः सांख्ययोग। संजय उवाच तं तथा कृपयाविष्टं शृणुपुराणकुलेक्षणं विषीदन्तमिदं वाक्य उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वा कषमलमिदं विषमे समुपस्थितम् अनार्युष्वसर्गय अकीर्तिं कर्मर्जुन। कलेभ्यमास्मगमः पार्थ नैतत्त्वयोऽप्यधत्यै क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भिक्षयामि परलोके हत्वार्थकामांस्तु गुरुहीनैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्नः कतरन्नो गरीयो यदि वा जयिं यदि वा नो जयेषु यानेव हन्त्वा निजजीविषाम स्तेव स्थिता प्रमुखे धार्तराष्ट्रा कापणदोषोपहतः स्वभाव पृच्छामि त्वां धर्मसम्मूढचेता यच्छेन्द्रियस्यान्निचिष्टं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमात्मां प्रपन्नम् न हि प्रपश्यामि भवानुदाय यच्छोकमुच्छोणपरीन्द्रियाणाम् अव्याप्य भूमा वसपत्वमृदं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्द मुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनं गताशुश्च नानुशोचन्ति पण्डिता। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यस्याम सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगामः पायिनो नित्या स्तांस्ति तिष्ठस्व भारत। यं हि न व्यथते येते पुरुषं पुरुषोर्षभ समदुःखसुखं धीरं
सोमृतव्याय कल्पते। नास्तो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तस्त्वनयोत्सद्वदर्शिभिः। अविनाशी तु तद्विद्वे येनं सर्वमिदं ततं। विनाशमव्ययस्यस्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्ययुक्ता शारिणः। अनाशिनो प्रमेयस्य तस्याद्युत्वस्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम्। उभौ तौ न च विजानीतो नायं हन्ति न हन्यते। न जायते विम्रियते वा कदाचित् नाय भूत्वा भविता वानुभूयः। एजो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। भेदा विनाशिनं नित्यं य एनमजमव्ययम्। कथं सः पुरुषः पार्थ धातयति हन्तिकम्। भाषांसि जीर्णानिथया विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि। नैनं छीदन्ति शस्त्राणि नैनं दहति पावकः। न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्यो यमदाह्यो य न क्लेद्यो शोष्य एव च। नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्यो य विकार्यो यः मुच्यते। तस्मादेवं विदिचेन्मम नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं। तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च। तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत। अव्यक्तनिधनान्येव तत्र सा परिदेवना। आचार्यवत् पश्यन्ति कश्चिदेन माश्चर्यवद्वदति तथैव चान्यः। आचार्यवच्चैनमन्यः शृणोति श्रुत्वाप्यनं वेद न चैव कश्चित्। देहि नित्यमवध्योऽयं देहि सर्वस्य भारत। तस्मात् तत्सर्वाणि भूतानि न त्वं शोचितुमर्हसि। सर्वधर्मप्रपञ्चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याद्वियद्चान्द्रयो क्षत्रियस्य न विद्यते। यच्छया चोपन्नं स्वर्गद्वारमवाप्तव्रतं। सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमदृशम्। अथ चेत्त्वमिमं धर्म्य संग्रामं च करिष्यसि। ततः सर्वधर्मकीर्तिं
च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां। सम्भावितस्य चाकीर्ति मरणादितिरिच्यते। भयाद्रणादुपरतं मन्स्यते त्वां महारथः। येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बहन वेदिष्यन्ति तवाहितः। निन्दस्तव सामर्थ्यं ततो दुःखतरं किं किम्। ततो दुःखतरं नु किम्। हतो वा प्रश्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्थित कौन्तेय युद्धाय कृतनिश्चय। सुखे दुःखे समे कृत्वा लाभालाभौ जयाजयौ। ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमा शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धनं प्रहास्यसि। देहाभिकर्मणो षष्ठी प्रत्यवायो न विद्यते। स्वल्पमपस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिरेकेहं कुरु नन्दन। बहुशाखाहयन्ताश्च बद्धयो व्यव्ययासायिनाम्। यमिमां पुष्पितां वाचं प्रवदत्यन्विपश्चितः। वेदवादरताः पार्थ नान्यदस्तीति वादिनः। कामात्मनः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगेष्वगतिं प्रति। भोगेश्वरप्रसक्तानां तयापहतचेतसाम्। व्यवसायात्मिका बुद्धिः समाधौ न विद्यते। त्रैगुण्यः विषया वेदा निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसस्वस्थो निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय। सिद्धयोः समो भूत्वा समत्वं योग उच्यते। दूरेण हावरं कर्म बुद्धियोगाञ्जनयः। बुद्धौ शरणमच्युच्छ कृपणः फलहेतवः। बुद्धियुक्तजहातिह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं
श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निष्फला समद्धावचला बुद्धिस्तथा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितिन्तिः किप्रभाषेत किमांसीत व्रजेत किम्। श्रीभगवान् उवाच प्रजह्याति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्यैवात्मना तुष्ट स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोध स्थितधीर्मुनिरुच्यते। यः सर्वत्राणभिस्नेहस्तत्प्राप्य शुभाशुभम् नाभिनन्दति नस्तेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चाप्यं कुर्मो कर्मोऽङ्गानिव सर्वश इन्द्रियाणीन्द्रियार्पार्थे वयस्स्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निहारास्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वेश्ये हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते। रागद्वेषवियुक्तेस्तु विषयानिन्द्रियेश्वरन् आत्मविषयविधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते। प्रसन्नश्चेतसो यासु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः प्रशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरते प्रज्ञां वायुर्नावमिवाम्भसि। तस्माद्यस्य महाबाहो दिग्गृहीतानि सर्वशः इन्द्रियाणि यदात्पार्थे वयस्तस्य प्रज्ञा प्रतिष्ठिता। यां निशा सर्वभूतानां तस्यां जागर्ति संयमी। यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनैः। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामाय प्रवंशिति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामनस्य सर्वान्
पुम्मा स्फुरति निःस्पृहः निर्ममो निरसङ्कार सः शान्तिमधिगच्छति। एषा ब्राह्मीस्थितिः पार्थ नैनां प्राप्य विमुह्यति। स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमिच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्ञायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तक्तिं कर्मणि घोरे मा नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्तं मया नघ। ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम्। न कर्मणां नारम्भान्ने कर्म्यः पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते हवशः कर्म सर्वः प्रकृतिजनैः गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्येन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रिये कर्मयोगस्तः सः विष्यस्यते। नियतं कुरु कर्म कर्मत्वं कर्म ज्यायो हाय कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येत कर्मणः। यज्ञार्थाः कर्मणो यन्त्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञां प्रजां सृष्ट्वा परोवाच प्रजापति अनेनं प्रसविष्यद्व मेषभोस्तिष्ठकामधुक्। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयपरमाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता तैर्दत्तान् प्रदायेभ्यो योर्भुङ्क्तेस्तेन एव स। यज्ञचित्तासि सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जन्ते त्वगं पापा येन पच्यत्यमकारणात्। अन्नादिभवन्ति भूतानि पर्जन्यादन्दसम्भवः। यज्ञा भवति पर्जन्यो
यज्ञः कर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्म साक्षरसमुद्भवं तस्मान् सवर्गदं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हय अघायुन्द्रिया रामो मोघं पार्थ स जीवति यस्वात्मरतिरेव स्यादात्मा तृप्तश्च मानव आत्मन्येव च सन्तुष्टस्तस्य कारं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो याचनं कर्म परमवाप्नोति पुरुषः कर्णनैव हि संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रहमिवापि संशयः कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तेवतरो जनः यत्प्रमाणं कुरुते लोकस्तन्निर्वर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि यदं न वर्तेयं जातु कर्मण्यतेन्द्रियत् मवर्तमानुवर्तन्ते मनुष्यां पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुयां कर्म चेदहं शङ्करस्य च कर्ता स्यां वहन्त्यायिमिमा प्रजा सक्तां कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांसस्तथा स्वीकीर्षो लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् तदाज्ञानं कर्मसाङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् मुक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते त्वत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणः गुणेषु वर्तन्त इति मत्वा न सञ्जते प्रकृतेर्गुणसम्मूढा सचन्ते गुणकर्मसु तान् कृत्स्न वेदो मन्दा कृत्सेन भिन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निर्ममो भूत्वा युध्यस्व विगतज्वर ये मे मतमिदं नित्य अनुष्ठन्ति मानवा श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतव्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानं विनास्तात् विद्विनष्टान् चेतसः सदृशं चेष्टते स्वस्या
प्रकृते ज्ञानवानपि प्रकृतिं यानि भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियार्थे रागद्वेषौ व्यवस्थितौ तयोर्नं वशमागच्छेत्तौ हास्य परिपत्तिनौ श्रेयांस्वधर्मो विगुणः परधर्मास्तवनुष्ठितात् सर्वधर्मनिधनं श्रेय परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाक्येन बलादेव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महात्पापा विद्ययेन महवीकरम् धूमेन व्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेन तमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोर्बुद्धिः रसस्याधिष्ठानमुच्यते एतैर्विमोहयतेषः ज्ञानमावृत्य देहिनां तस्मात्त्वमिन्द्रियाणां यादौ नियम्य भरतर्षभ पापमानं प्रजह्योऽयं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परण्यानि हरीन्द्रियः परं मनसस्तु परार्बुद्धिः यो बुद्धेः परमस्तुतः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मनात्मना जहि शत्रु महाबाहो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोग नाम तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ चतुर्थोऽध्यायः ज्ञानकर्मसंन्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वामनवे प्राह मनुहृक्ष्वा कवे ब्रवीत्। एवं परम्परा प्राप्तमिमं राजश्रयो विदुः सकालेनेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातन भक्तोऽसि मे सखा चेति रहस्यं योतिदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नवः आयात्मा भूतानामीश्वरोऽपि प्रकृतिं स्वामधिष्ठाय
सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मेत्तिभ्य एवं यो वेत्ति तत्त्वतः, त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया मापुपाश्रिता, बहवो ज्ञानतपसा पूता मद्भवान्मागता। ये यथा मा प्रपद्यन्ते तांस्त्वथैव भजाम्यहम्। मम वर्मानुवर्तन्ते मनुष्यां पार्थ सर्वशः, काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिं वर्वति कर्मजा, चातुर्वर्ण्यं मया सृष्टं गुणः कर्म विभागशः। तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मायोऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः, कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतं। किं कर्मेति कवयोऽप्यत्र मोहिता, तत्ते कर्म वक्ष्यामि यज्ज्ञात्वा मोक्षये शुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः, अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मणस्य ह्यः पश्ये कर्मणं च कर्मज, यः बुद्धिमान् मनुष्येषु यः युक्तः कृच्छ्न कर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः, ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्तं कर्मफलासङ्गं नित्यतृप्तो निराश्रयः, कर्मण्यप्रवृत्तोऽपि नैवं किञ्चित् करोति च। निराशीर्यतचित्तात्मा त्यक्तः सर्वपरिग्रहः, शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदच्छालभसन्तुष्टो द्वन्द्वातीतो विमत्सरः, समसिद्ध्वावसिद्धो च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानविवस्थितचेतसः, यज्ञायाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं, ब्रह्मैव तेन गन्तव्यः ब्रह्मकर्मा समाधिना। दैवमेवापरे ज्ञेयं योगिनः पर्युपासते, ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्यते। श्रोत्रादीनिन्द्रियाण्यन्ये
संयमाग्निषु जुह्यते शब्दादीन् विषयान्यन्य इन्द्रियाणि जुह्यते सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगज्ञानो जुह्यते ज्ञानदीपते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतः संचितव्रता आपाने जुह्यते प्राणं प्राणे पानं तथा परे प्राणापानगतिरद्वा प्राणायामपरायणा अपरे नियतेहारः प्राणान् प्राणेषु जुह्यते सर्वेऽप्येते यज्ञविदो यज्ञक्षिप्तितकल्मषा यज्ञशिष्टामृतर्भोजो यान्ति ब्रह्म सनातनं नायं लोकोक्तयज्ञस्य कृतन्योः कुरुश्रुतम् एहं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्वितान् सर्वानेवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयज्ञाय ज्ञानयज्ञः परन्तप सर्वकर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्वि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पूर्णमो मेवं यास्यासि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मनयोऽपि अपि चेदसि पापेभ्यं सर्वेभ्यं पापकृत्तम सर्वः ज्ञानप्लेनैव वृजिनं सन्तरिष्यसि यथेध्नांसि समिद्धवोऽग्निं भस्मात् सात्कर्तुर्यर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मासात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्त्वयं योगसंसिद्धिः कालेनात्मानि विन्दते श्रद्धावान् ज्ञानं तत्परः संयतेन्द्रियः ज्ञानलब्ध्वा परां शान्तिमचिरेणाधिगच्छति अग्न्यशाश्च तदानश्च संशयात्मा विनश्यति नायं लोकेऽस्ति न परो न सुखं संशयात्मनः योगसंस्थस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि लिप्तन्ति न धनञ्जय तस्माद्ज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः चित्त्वेन संशययोग तिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ पञ्चमोऽध्यायः कर्मसंन्यासयोगः। अर्जुन उवाच संन्यासं कर्मणा कृष्ण पुनर्योगं न संशयसि
एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसः करावुभौ तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसंन्यासी यो न तिष्ठति न काङ्क्षति तद्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक् बाला प्रबन्धन्ति न पण्डितः एकमप्यस्यास्थितः सम्यक् गुह्ययो विद्यते फलम्। यत्साङ्ख्ये प्राप्ते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं स योगं च यः पश्यति स पश्यति। संन्यास्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तोर्मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैवं किञ्चित् करोमीति युक्तो मन्येत तद्ब्रवीत्। पश्यन् च शृण्वन्स्पृहः तञ्चिन्तयन् च पश्य च प्रलपन् विसृजन् गृह्य नोन्मेषन्निमिरन्नपि। इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति च लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण सक्तो निबध्यते फले सक्तो निबध्यते। सर्वकर्माणि मनसा संयस्यास्यति सुखं वशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तुं न कर्माणि लोकस्य सृजति प्रभो। न कर्मफलसंयोग स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापं न चैव सुकृतं विभो। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञाने तु तत्त्वज्ञानं येषां नाशीत्ममात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परम्। तदबुद्धस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्यः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाकेश्च पण्डितां शमिदर्शिनः। इहि वेद्यर्जितः सर्गो येषां साम्ये स्थितं मनः। न दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताम्। न प्रयस्यते प्रियं प्राप्यं नोद्विजेत् प्राप्यय। स्थिरबुद्धिरसम्मूढो
ब्रह्मविद् ब्रह्मणि स्थित ब्रह्मस्पर्शे स्वक्तात्मा विन्द्यातात्मनि यत्सुखम् सब्रह्मयोगयुक्तात्मा सुखं च मनसुष्णुते। ये हि संस्पर्शजां भोगा दुःखयोनिर एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुध शक्नोति ह वै योगः शक्नोति हैव यः सोढुं प्राक् शरीरो विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः सुखिनरः योऽन्तः सुखोऽन्तराराम अस्थान् ज्योतिर एव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं मृषयः क्षीणकल्मषा छिन्नद्वेषा यतात्मनः सर्वभूतहिते रता कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वार्बरीयाश्च चक्ष्वैवान्तरे भ्रुवौ प्राणापानसमौ कृत्वा नासाभ्यन्त्यचारिणौ यतेन्द्रियः यमनोबुद्धिः मुनिर्मोक्षपरायण वेगदेच्छाभयक्रोधो यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मा शान्तिमृच्छते। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसंन्यासयोगो नाम पञ्चमोऽध्यायः। श्रीकृष्णार्पणमस्तु। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितं कर्मफलं कार्यं कर्म करोति यः सत्सन्न्यासी योगी च न निरग्रे न चाक्रिय न सन्न्यासमितः प्राहुः योगं तं हृदि पाण्डव न संन्यस्तिसङ्कल्पो योगी भवति कश्चन आरुरुक्षो मुनिर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हि इन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते। उद्वदेदात्मनात्मानं नात्मानं वसादयेत् आत्ममेव यज्ञात्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मा मनस्तस्य येनात्मैवात्मना चित् अनात्मनस्तु ते शत्रुः वर्तेतात्मविशस्त्रुवत् जितात्मनः प्रशंसांस्त्य
परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञाय ततृप्ता आत्मा कुटस्थविजितेन्द्रियः युक्तः इत्युच्यते योगी समलोष्टाकशकाञ्चन। सुह्यमिन्द्रार्युदासीन मध्यस्थत्वयबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीतदस्मानं सततमात्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरः परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थितरामानसमात्मनः नात्युच्चितं नातिनीचं चैलाजिनः कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत्तच्चितेन्द्रियः उपविश्यासने युञ्जतोऽगमात्मविशुद्धये समं कायशिरोरिव धारयन्नचलं स्थिरः समप्रेक्ष्य नासिकाग्रं स्वं दिशानवलोकयन् प्रशान्तात्मा विगतब्रह्मचारिव्रते स्थितः मनस्संयम्यमुच्चितो युक्त आसीत् तत्परः युञ्जनैवं सदात्मानं योगिनियतमानसः शान्तिनिर्वाणपरमां मत्संस्थामधिगच्छति नात्यसन्नस्ततो योगो अस्ति न चैकतामशत न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेतसकर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्त आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोमपास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मानि तुष्यते सुखमात्यन्तिकं यत्त बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलवित्पत् यं लब्ध्वा च परं लाभं मन्यते नाधिकं तत् यस्मिन् स्थितो न दुःखेन गुरुणापि निविचाल्यते तं विद्या दुःखसंयोगो वियोगं योगिसंज्ञितं न निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्तत शनैः शनैरुपरमेद बुद्धिया धृतिगृहीतया आत्मं संस्थं मनः कृत्वा
किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्च मनस्थिरं ततस्ततो नियम्येत दात्मन्येव वशं नयेत्। प्रशान्तः मनसं ह्योऽहं योगिनं सुखमुत्तमम् उपत्तेः शान्तरजसं ब्रह्मभूतं कल्मषम् युञ्जनैवं सदात्मानं योगी विगतकल्मष सुखेन ब्रह्मसंस्पर्श अनन्तं सुखमनुष्यते। सर्वभूतस्तदात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र सर्वच्च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितं यो मां भजत्येत्त्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुनः सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि ततश्चल स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृशं तस्याहं निग्रहं मन्ये वायोरिव दुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंयतात्मना योगो दुष्प्राप इति मे मतिः वंशयात्मना तु यतता शक्यवाप्नुयात्। अर्जुन उवाच अयति श्रद्धयोपेतो योगाचल्यमतमानस अप्राप्य योगसंसिद्धिं काङ्गति कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्ट सच्छिन्नाभ्रमिवनश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः प्रति। एतन्मे संशयः कृष्ण छेतुमर्हसि च त्वदन्यः संशयस्यास्य छेतान्न यः पद्यते। श्रीभगवानुवाच पार्थ नैवेह विनाशस्तस्य विद्यते नाहि कल्याणकृत् दुर्गतिं तात गच्छति प्राप्य पुण्यकृता लोका नुषित्वा शाश्वती समा। शुचीनां श्रीमतां देहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम्। एतद्विदुर्लभस्तरं लोके जन्म यदृशं तत्र तं बुद्धसंयोगं लभते पौरदेहिकं यतते च ततो भूय
सिद्धो कुरु नन्दन पूर्वाभ्यासेन नैव हीयते हावशोऽपि स जिज्ञासुरभियोगस्य सप्तब्रह्मातिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्मसंसितो याति परमां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मदगतेनान्तरात्मना श्रद्धावान् यो मां समे युक्ततमो मतः। ओम तत्सदिति। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। શ્રીકૃષ્ણાર્પણમસ્તુ। આત્મીય સ્વજનો, હવે આવતીકાલે અધ્યાય 7 થી 12 આપણે લઈશું। ત્યાં સુધી એકવાર ખૂબ ભાવપૂર્વક જયકારો બોલાવીએ। શ્રી કૃષ્ણ કનૈયા લાલ કી જય, શ્રી દ્વારિકાધીશ કી જય।